नम नम्म संस्कृति नमे नम्म जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जगदोत्पत्ति करते च स्थिति संहार हेतवे भवपाश विमुक्ताय दत्तात्रेय नमोस्तु ते चराजन्म विनाशाय देह शुद्धिकराय च दिगंबरादया मूर्ते दत्ताे नमोस्त कर्पूरकाय ब्रह्मूर्तिधराय चेदशास्त्रपरिज्ञा दत्तात्रेय नमोस्तु ते ह्रस्वीर्घकृशस्थूलनाम गोत्र विवर्जित पञ्चभूतैकदीप्ताय दत्तात्रेया यज्ञभूते च यज्ञाय यज्ञरूपधराय यक्न्या च यज्ञप्रियाय सिद्धाय दत्तात्रेयनं स्तुते आदौ ब्रह्ममध्ये विष्णुरन्ते देव सदा सदाशिवा मूर्तित्रयस्वरूपाय दत्तात्रेयानं स्तुते भोगालयाय भोगाय योगयोग्याय धारिणी जितेन्द्रियचितज्ञाय दत्तात्रेयान दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितः परब्रह्म दत्तात्रेय नमोऽस्तु ते जम्बुद्वीपमहाक्षेत्रे मातापुरवासिनी जयमाना सतां देवा दत्तात्रेयन। वर्तते भिक्षाटनम गृहे ग्रामे पात्रम हेममय करे नाना स्वादमयी भिक्षा दत्तात्रेय नमोस्तु अवधूत सदानंदा परब्रह्मस्वरूपिणी विदेह देह रूपाया दत्तात्रेय नमोऽस्तु ते सत्यं रूप सदाचारा सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाणि वनमाला सुकन्दरा यज्ञस्सूत्रधरब्रह्मन् दत्तात्रेय नमोस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्रा दत्तात्रेय नमोस्तु ते दत्तविद्याढ्यलक्ष्मी स दत्तस्वात्मस्वरूपिणी निर्गुणरूपाय दत्तात्रेय नमोस्तु ते शत्रुनाशपरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं क्षयं याति दत्तात्रेय नमोस्तु ते इदं स्तोत्रं महदिव्यं दत्तप्रत्यक्षकारकम् दत्तात्रेयप्रसादच्छा नारदेन प्रकीर्तितम् इति श्रीनरदपुराणे नारदविरचित श्रीदत्तात्रेयस्तोत्रं सम्पूर्ण नम संस्कृति नम हेमे